जय श्री राम। श्रीमद् वाल्मीकि रामायणम सुंदरकांडम एकचत्वारिंशः सर्गः। हनुमता प्रमदावनस्य विध्वंसः। सचिवाग्भिः प्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्माद्देशादपाक्रम्य चिन्तयामास वानरः। अल्पशेषमिदं कार्यं दृष्टेयमसिते क्षणा त्रीनुपायानतिक्रम्य चतुर्थ इह दृश्यते। न साम रक्षा सुगुणाय कल्पते न दानमरथोपचिते सुयुज्यते। न भेद साध्या बलदर्पिता जना पराक्रमस्ते सममेह रोचते। न चास्य कार्यस्य पराक्रमाद्रिते विनिश्चयः कश्चिदिहोपपद्यते। हतप्रवीराश्चरणे तु राक्षसा कथञ्चिदीयुर्यदिहाद्यमार्दवम्। कार्ये कर्मणि निर्वृत्ते यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन स कार्यं कर्तुमर्हति। न हेका साधको हेतु स्वल्पस्यापीह कर्मणः। यो ह्यर्थं बहुधा वेद स समर्थोर्थ साधने इहैव तावत् कृतनिश्चयो ह्यहं। बृजेयमद्य प्लवज्ञेश्वरालयं परात्मसम्मर्दविशेषतत्त्ववित् ततः कृतं स्यान्मम भर्तृशासनम्। कथं नु खल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह। तथैव खल्वात्मबलं च सारवत् समानयेन्मां चरणे दशाननः। ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलं सयायिनम्। हृदि स्थितं तस्य मतं बलं च सुखेन मत्वाहमिता पुनर्बृजे। इदमस्य नृशंसस्य नन्दनोपममुत्तमं वनं नेत्रमनाकान्तं नानाद्रुमलतायुतम्। इदविध्वंसयिष्यामि शुष्कं वनमिवानलः। अस्मिन् भग्ने तथा कोपं करिष्यति स रावणः। ततो महत्स्वा च महारथद्विपं बलं समानेष्यति राक्षसाधिपः। त्रिशूलकालाय सपट्टिसायुधं ततो महद्युद्धमिदं भविष्यति। अहं च तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरभङ्गविक्रमैः क्रमः। निहत्य तद् रावणचोदितं बलं सुखं गमिष्यामि हरीश्वरालयं। ततो मारुतवत्क्रुद्धो मारुतिर्भीमविक्रमः। उरुवेगेन महता द्रुमान् क्षेप्तुमथारभत्। ततस्तद्हनुमान् वीरो बभञ्ज प्रमदावनम्। मत्तद्विजसमाघुष्टं नानाद्रुमलतायुतं तद्वनं मथितैर्वृक्षैर्भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवा प्रियदर्शनम्। नानाशकुन्तभिरुतैः प्रभिन्नसलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतैः। न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुलावरणा रेजुर्व्यूहला इव ता लता। लताग्रहैश्चित्रग्रहैश्च साधितैर्व्यालैर्मृगैरार्तरवैश्च पक्षिभिः। श्रीलाग्रहैरुन्मथितैस्तथा गृहैः प्रणश्च रूपं तदभून्महद्वनम्।
सा ब्यूहला शोकलता प्रताना वनस्थली शोकलता प्रताना जाता दशास्य प्रमदा वनस्य कपेर्बलाद्धि प्रमदा वनस्य तथा सकृत्वा जगति पतेर्महान् महद्व्यलीकं मनसो महात्मना युयुत्सुरेको बहुभिर्महाबलये श्रिया ज्वलस्तोरणमाश्रितः कपिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदि काव्ये सुंदरकांडे एकचत्वारिंशः सर्गः।